सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी। एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनं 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 सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी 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 एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनं सर्वबाधाप्रशमनं। त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम् सर्वबाधाप्रशमनं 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 त्रैलोक्यस्याखिलेश्वरी। एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम्। सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरि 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 एवमेव त्वया कार्यम्। अस्मद्वैरिविनाशनं सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी। एवमेव त्वया कार्यम् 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 अस्मद्वैरिविनाशनं।